शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य दुरितवक्त्राद्या पारिषद्या परशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतादं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनाद् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्दनवं पुनरेवाभ्यभाषदा श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्दकं कमर्चन्द प्राप्नयुर्मानवा शुभं को धर्म सर्वधर्माणां भवदः परमो मदः किं जगन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यं च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मदः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चै नरः सदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः यतः सर्वाणि भूतानि भवन्त्यान्ति युगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापकं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तदा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकी नंदन सृष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शङ्खबृन्नन्दगी चक्रीति कीलकं शाङ्गधन्वा गदाधर इत्यस्त्रं रदाङ्गपाणिरक्षोप्य इति नेत्रं त्रिसामासामगसामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानं क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां माला क्लुप्तास्तनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीन पुनीयादरिनलिनगता शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदसुरनीलचन्द्रसूर्यौ च नेत्रे कर्णावासा शिरौ दौर्मुखमपि दगनो यस्य वास्तेयमब्धिः अन्धस्तं यस्य विश्वं सुरनरघरघोभोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमद्भुतश्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ नमो भगवते वासुदेवाय ॐ विश्वस्मै नमः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानोर्भूतानिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः
स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनक अनादिनिधनो दादा विदादा दादुरुत्तमक अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टस्तविष्टस्तविरो ध्रुवक अग्राह्य शाश्वत कृष्णो लोकिताक्षप्रदर्दनक प्रबुद्धस्तिकगुप्ताम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ षष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनक ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमक अनुत्तम दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शर्मा विश्वरेता प्रजाभवक अहः संवत्सरो व्याल प्रत्यय सर्वदर्शनक अजः सर्वेश्वर सिद्ध सिद्धि सर्वाधिरच्युतक वृषागपिरमेयात्मा सर्वयोग विनिसृतक वसुर्वसुमना सत्य समात्मा संमिदः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुजिश्रवाक अमृतः शाश्वतस्थाणोर्वरारोहो महातपाक सर्वगः सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रचतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनको विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघशुचिरूर्जितः अधीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अधीन्द्रयो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश वपु श्रीमान् अमेयात्मा महाद्रदत् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंस सुवर्णो भुजगोत्तमः हिरण्यनाभस्सुतभा पद्मनाभ प्रजापतिः अमृत्युः सर्वधृत्सिंहा सन्दादा सन्धिमान् स्थिरः अजो दुर्मर्शन शास्ता विश्रुतात्मा सुरारिका गुरुर्गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिषस्रग्वि वाजस्परिदुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अहः संवर्तगो वह्निरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधु जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुजिः सिद्धार्थ सिद्धसङ्कल्प सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहत्रूपा शिपिविष्टप्रकाशनः ओजस्तेजोदितर प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगदस्सेदो सत्यधर्मपराक्रमः भूतभव्यभवन्नाद पवनः पावनो नलः कामः कामकृत्कान्दः कामः कामप्रदप्रभुः युगादिकृत्युकावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्टेष्टाशिकण्ठी नकुशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदितप्राणप्राणदो वासवानुजः अभानिन्दरधिष्ठान अप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तार शूरः शौरिर्जनेश्वरः अनुकूलशदावर्त पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भशरीरभृत् महर्दरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अधुलशरभो भैम समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेदुर्दामोदरः सखः महीधरो महाभागो वेगवानमिदाशनः उद्भवक्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गगनो गुगः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्ति परमस्पष्टतुष्टः पुष्टः सुभेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राण प्राणद प्रणव पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुः सुदर्शन काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावणस्ताणु प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमक्षामः समीखनः यज्ञ इज्यो महे जज्जक्रदुः सत्र
सर्वत्र सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृदः सुमुखः सूक्ष्म सुगोगः सुगतः सुकृत मनोहरो जितक्रोधो वीरबाहुर्विदारणः व्यावनस्वाविशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सी रत्नगर्भोदनेश्वरः धर्मगुद्धर्मी सतसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विदादा कृतलक्षणः कवस्त्य नेमि सत्त्वस्था सिंहो बोधमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमभो मृतभः सोमः पुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दार्शाखः सत्त्वतां पदिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निन्द्रनन्दात्मा मकोन्दिशयोऽन्तकः अजो महार्घस्वाभाव्यो जिदामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपदिः त्रिपदृद्धशान्त्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गगनो गुप्तचक्रगदाधरः वेदास्वाङ्कोचितः कृष्णो दृढः सङ्घर्षणच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा कण्डपरशु दारुणो द्रविणपदः त्रिवत्स्वित् सर्वदृग्व्यासो वाजस्परिदयो निजः त्रिसामा सामगः साम निर्वाणं भेषगं भिषगं सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणं शुभाङ्गः शान्तिदः सृष्टा कुमुदः कुवलेशयः कोकितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृगात्मा संक्षेप्ताक्षेमकृच्छिपः श्रीवत्सवक्षा श्रीवासा श्रीपदी श्रीमदामरः श्रीधश्रीश श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेया श्रीमा लोकत्रयाश्रयः स्वक्षस्वङ्गशदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्न सर्वदक्षक्षूरनीश शाश्वतस्थिरः पूषयो भूषणो भूतिर्विशोगशोगनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्युक्तौमिद विक्रमः कालनेमिनिगा वीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशभः केशिका हरिः कामदेवः कामबालः कामी कान्तकृतागमः अनिर्देश बभू विष्णु वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाकविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोदारणप्रियः पूर्णपूरयिता पुण्यकीर्तिनिरामयः मनोजवस्तीर्थकरो वसुरेधा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना कविः सद्गदी सकृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठा सन्निवासस्यामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः तर्पका दर्पदो दृप्तो दुर्धरो धवराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः एको नैक सभाकाकिङ्कं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचङ्गदाङ्गदी वीरकापिशमशून्यो कृताचीरचलञ्जलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधामेधजो धन्य सत्यमेधाधराधरः तेजो वृषोदुदिधर सर्वशस्त्रं प्रदाम्बरः प्रग्रहो निग्रहो व्यङ्गो नैगशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहो चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्भेदविधेदपाद समावर्तो निवृतात्मा दुर्जयो दुरिधिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुदन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्दः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महाक्रतो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशो मृतवभु सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजिच्चत्रुतापनः नैग्रो दोदुम्बरश्चत्तच्चाणो नान्द्रनिषूदनः सहस्राक्षी सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनको चिन्त्यो भयकृद्भयनाशनः अनुर्भृतर्कृतस्थूलो गुणभिन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रमश्रमणक्षाम सुबर्णो वायुवाकनः
धनुर्धरो धनुर्वेदो दण्डो दयमिदातमः अपराजितः सर्वसखो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्कोर्ग प्रियकृत्प्रीतिवर्धनः विगाय सद्गतिर्ज्योति सुरुजित्विदविद्बुभुः रविर्विरोचनः सूर्य सविदारविरोचनः अनन्दो कुतबुद्भोक्ता सुगतो नैकजोग्रजः अनिर्भिन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनात् सनत्तनतमः कपिलः कपिरप्ययः स्वस्ति दस्वस्ति कृत्स्वस्ति स्वस्ति बुत्स्वस्ति दक्षिणः अरौद्रौ कुण्डली चक्री विक्रमूर्जितशासनः शब्दाधिका शब्दसखा शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमा वीदभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिका पुण्यो दुःस्वप्ननाशनः वीरकारक्षणः सन्दो जीवनपर्यवस्थितः आनन्दरूपो नन्दश्रीजितवन्युर्भयापकः चतुरश्रोगभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुजिराङ्गतः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दादा पुष्पकासप्रजागरः ऊर्ध्वगः सप्तदाचार प्राणद प्रणवपणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेगात्मा जन्म मृत्युजरादिकः भुर्भुवस्वस्तरस्तारः सविता प्रपितामहः यज्ञो यज्ञपरित्यज्ञो यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यग्नि यज्ञभुक्यज्ञसाधनः यज्ञादकृत्यज्ञगुह्य अन्न अन्नाद एव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवगी नन्दनः स्रष्टाक्षिदीश पावनाशनः शङ्खभिन्नन्दगी चक्री शाङ्गधन्वागदाधरः रदाङ्गपाणिरक्षोभ्य सर्वप्रकरणायुधः सर्वप्रकरणायुध ओं नम इति वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवो अभिरिक्षतु वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवो अभिरिक्षतु वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवो अभिरिक्षतु श्रीवासुदेवो अभिरिक्षतु ओं नम इदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्या नाम शेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमूत्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योधनसमृद्धस्य शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजाति चाप्नुयात् प्रजाः भक्तिमान् यः सदोताय शुचिगद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अजलाश्रय प्राप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचित् आप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो दुधिमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बन्धो मुच्येत बन्धनात् भयान्मुच्येत वीदस्तु मुच्येदापन्न आपदः दुर्गानत्तितरत्याशु पुरुषः पुरुषोत्तमं सुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेव भक्तानाम शुभं विद्यते क्वचित् जन्म मृत्युञ्जराव्याधि भयं नैवोपजायते इमं स्तवमदीयाना श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौसचन्द्रार्कनक्षत्रं कं दिशो दुर्मखो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजोबलं धृतिः वासुदेवात्मरज्ञाकु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि दातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तदा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्रान् विज्ञानमेधस्तर्वं जनार्दनात् एको विष्णुर्महद्भूतं बृहद्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेते इच्छत् पुरुषः श्रेयः प्राप्नुं सुखानि च विश्वेश्वरमजं देवं जगदप्रभुमव्ययं भजन्ति ये पुष्कराक्षं नदे यान्ति पराभवं नदे यान्ति पराभव ओं नम इति श्री अर्जुन उवाच पद्मभद्र विशालाक्ष पद्मनाभसुरोत्तमं भक्तानामनुरुक्तानां त्रादा भव जनार्दन
श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव शोकमेघेन श्लोकेन स्तुतयेव न संशयः सुधयेव न संशय ॐ नम इति श्रीव्यासोवाच वासनाद् वासुदेवस्य वासिदम्बुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नम इति श्रीपार्वतीवाच केनोपायेन लघुना विष्णुनाम सहस्रकं पठ्यते पंडित नित्यं सोढुमिच्छाम्यहं प्रभु श्री ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ओं नम इति श्रीब्रह्म उवाच नमोऽस्तनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नम ओं नम इति श्रीसञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूते ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताभिषन्नाशिथिलातपीता घोरेश च व्याधिशो वर्तमानाः सत्कृत्यनारायण शब्दमात्रं निमित्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि ओं नमो भगवते वासुदेवाय।